अथ द्वाविंशतितमं दशकम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे। गुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशीलां कुलटां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः दधौ भवन्नाम युते सुते रतिम्। समृत्युकाले यमराजकिङ्करान् भयङ्करान् स्त्रीनभिलक्षयन् भिया। पुरा मनाक्त्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात्। पुरोभिपेतुर्भवदीयपार्षदाश्चतुर्भुजा पीतपटा मनोरमाः। अमुं च सम्पाश्य विकर्षतो भटान् विमुच्यतेत्यारुरुधुर्बलादमे। निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन्। भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः। न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यां विहिताव्रतादयः पुनन्ति पापं न लुनन्ति वासनाम्। अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता। यदग्रहीन्नाम भयाकुलो हरेरिति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः। यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इति ऋतैर्याम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते। भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति। स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। श्रीहरये नमः।